ॐ पितृदेवताभ्यो नमः। ब्रह्मोवाच स्वदोच्चारमात्रेण तीर्थस्नानीय भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयं फलं लभेत्। स्वधा स्वधा स्वधे नित्ये यदि मातरं स्मरेत् श्रद्धयस्य फलवाप्नोति कालस्य तर्पणस्य च। साराद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेच्छराद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं तिरस्सन्ध्यायः पठेन्नरः पित्राणां विनीतां स लभेत् साध्वीं पुरतरगुणान्वितं। पित्राणां परणातुल्यं त्वमधिजीवनरूपिणीं श्राद्धाश्च च श्राद्धादीनां फलपरं बर्हि गच्छः मनस्मनः पित्राणां तृष्टिहेतवे। सम्परीये द्विजातीनां ग्रहाणां वृद्धिहेतवे नित्या त्वं नित्यस्वरूप्यासि गुणरूपासि सवरैरते। आविर्भावस्थिरो भावः स्रष्टो च परलये तव। ॐ स्वस्तिश्च नमः स्वाहा स्वधा त्वं दक्षिणा त्वया निरूपिताश्चतुर्वेदैर्षट्परश्चात्कर्मिणां। पुरा स्त्रीवं स्वधा गोपी गोलोके राधिका सखिः। धरोसि स्वधात्मानं कृतं तेन स्वधा स्मृता इत्येवमुक्ता च ब्रह्मलोके च सन्दसि। तस्थो च सहसा सद्य सदा साविर्बभूवः। तदा पित्रस्य परददो तामेव कमलाननां तां सम्प्राप्य युयस्ते च पितरयश्च परहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः सस्नातः सर्वतीर्थेषु वेदपाठं फलं लभेत्। ॐ पितृदेवताभ्यो नमः। ब्रह्मोवाच स्वदोच्चारमात्रेण तीर्थस्नानीय भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयं फलं लभेत्। स्वधा स्वधा स्वधे नित्ये यदि मातरं स्मरेत् श्रद्धयस्य फलवाप्नोति कालस्य तर्पणस्य च। साराद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेच्छराद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं तिरस्सन्ध्यायः पठेन्नरः पित्राणां विनीतां स लभेत् साध्वीं पुरतरगुणान्वितं। पित्राणां परणातुल्यं त्वमधिजीवनरूपिणीं श्राद्धाश्च च श्राद्धादीनां फलपरं बर्हि गच्छः मनस्मनः पित्राणां तृष्टिहेतवे।
संपरीये द्विजातीनां ग्रहाणां वृद्धिहेतवे नित्या त्वं नित्यस्वरूप्यासि गुणरूपासि सवरैरते अविर्भावस्थिरो भावः स्रष्टो च परलये तव ॐ स्वस्तिश्च नमः स्वाहा स्वधा त्वं दक्षिणा त्वया निरूपिताश्चतुर्वेदैर्षट्परश्चात्कर्मिणां पुरा स्त्रीवं स्वधा गोपी गोलोके राधिका सखिः धरोसि स्वदात्मानं कृतं तेन स्वदा स्मृता इत्येवमुक्ता च ब्रह्मलोके च सन्दसि तस्थो च सहसा सद्य सदा साविर्बभूवः तदा पित्रस्य परददो तामेव कमलाननां तां सम्प्राप्य युयस्ते च पितरयश्च परहर्षिताः सदा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः सस्नातः सर्वतीर्थेषु वेदपाठं फलं लभेत्। ॐ पितृदेवताभ्यो नमः। ब्रह्मोवाच स्वदोच्चारमात्रेण तीर्थस्नानीय भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयं फलं लभेत् स्वधा स्वधा स्वधे नित्ये यदि मातरं स्मरेत् श्रद्धयस्य फलवाप्नोति कालस्य तर्पणस्य च साराद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभेच्छराद्धशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधेत्येवं तिरस्सन्ध्यायः पठेन्नरः पित्राणां विनीतां स लभेत् साध्वीं पुरतरगुणान्वितं पित्राणां परणातुल्यं त्वमद्विजजीवनरूपिणीं श्राद्धाश्चत्रीदेवी च श्राद्धादीनां फलपरं बर्हि गच्छः मनस्मनः पित्राणां तृष्टिहेतवे संपरीये द्विजातीनां ग्रहाणां वृद्धिहेतवे नित्या त्वं नित्यस्वरूप्यासि गुणरूपासि सवरैरते अविर्भावस्थिरो भावः स्रष्टो च परलये तव ॐ स्वस्तिश्च नमः स्वाहा स्वधा त्वं दक्षिणा त्वया निरूपिताश्चतुर्वेदैर्षट्परश्चात्कर्मिणां पुरा स्त्रीवं स्वधा गोपी गोलोके राधिका सखिः धरोसि स्वदात्मानं कृतं तेन स्वदा स्मृता इत्येवमुक्ता च ब्रह्मलोके च सन्दसि तस्थो च सहसा सद्य सदा साविर्बभूवः तदा पित्रस्य परददो तामेव कमलाननां तां सम्प्राप्य युयस्ते च पितरयश्च परहर्षिताः सदा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः सस्नातः सर्वतीर्थेषु वेदपाठं फलं लभेत्। ॐ पितृदेवताभ्यो नमः।
ब्रह्मोवाच स्वदोच्चारमात्रेण तीर्थस्नानीय भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयं फलं लभेत् स्वधा स्वधा स्वधे नित्ये यदि मातरं स्मरेत् श्रद्धयस्य फलवाप्नोति कालस्य तर्पणस्य च साराद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभेच्छराद्धशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधेत्येवं तिरस्सन्ध्यायः पठेन्नरः पित्राणां विनीतां स लभेत् साध्वीं पुरतरगुणान्वितं पित्राणां परणातुल्यं त्वमद्विजजीवनरूपिणीं श्राद्धाश्चित्रीदेवी च श्राद्धादीनां फलपरं बर्हि गच्छः मनस्मनः पित्राणां तृष्टिहेतवे सम्परीये द्विजातीनां ग्रहाणां वृद्धिहेतवे नित्या त्वं नित्यस्वरूप्यासि गुणरूपासि सवरैरते आविर्भावस्थिरो भावः स्रष्टो च परलये तव ॐ स्वस्तिश्च नमः स्वाहा स्वधा त्वं दक्षिणा त्वया निरूपिताश्चतुर्वेदैर्षट्परश्चात्कर्मिणां पुरा स्त्रीवं स्वधा गोपी गोलोके राधिका सखिः धरोसि स्वधात्मानं कृतं तेन स्वधा स्मृता इत्येवमुक्ता च ब्रह्मलोके च सन्दसि तस्थो च सहसा सद्य सदा साविर्बभूवः तदा पित्रस्य परददो तामेव कमलाननां तां सम्प्राप्य युयस्ते च पितरयश्च परहर्षिताः स्वदा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः सस्नातः सर्वतीर्थेषु वेदपाठं फलं लभेत्।